त्रिकूटशृङ्गाक्रदले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तिलाङ्गूलकृताशिमाली व्यराजतादित्य इवार्षिमाली स राक्षसांस्तान् सुबाहुंश्च हत्वा वनं शपं गत्वा बहुपादवं दत् विसृज्य रक्षो भवनेषु चाग्निं जगाम रामं मनसा महात्मा ततस्तुतं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतिष्ठुर्देवगणाश्च सर्वे बङ्कत्वा वनं महातेज हत्वा राक्षांसि संयुगे तत्त्वा लङ्कापुरीं रम्यां नराजस महाकविः तत्र देवास गन्धर्वा सिद्धाश्च परमर्षय दृष्ट्वा लङ्कां प्रदत्तां तां विस्मयं परमं गता तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकविं कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्रुष देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधर किन्नराश्च भूतानि सर्वाणि महन्ति तत्र जग्मुः परां प्रीतिमतुल्यरूपाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रीकायां संहितायां सुन्दरकाण्डे लङ्कादाहो नाम चतुःपञ्चाशत् सर्गः।